I have a special place in my heart for Kanchi Paramacharya. He was the embodiment of simplicity. True beauty lies only in simple living. Once, he appeared in my dream and placed 2 fruits in my hand. I was thrilled. But when I was hesitant to accept those fruits, he said, "Do you know what these fruits are? One is beauty, and another is truth. That which is beautiful is always the truth, and that which is truth is always beautiful. Both of them are the same. So don't differentiate between them. They are one and only one, representing the Advaitic experience. If we attain such an Advaitic experience, all our karmas will get extinguished." श्रीशङ्कराचार्यवर्यं सर्वलोकैकवन्द्यं भजे देशिकेन्द्रं श्रीशङ्कराचार्यवर्यं सर्वलोकैकवन्द्यं भजे देशिकेन्द्रं श्रीशङ्कराचार्यवर्यम् धर्मप्रचारेति दक्षं योगी गोविन्दपादाप्तसन्न्यासदीक्षं दुर्वादिगर्वापनोदम् पद्मपादादिशिष्यालि संसेव्यपादं श्रीशङ्कराचार्यवर्यं सर्वलोकैकवन्द्यं भजे देशिकेन्द्रं श्रीशङ्कराचार्यवर्यम् शङ्काद्रिदम्भोलिलीलम् किङ्कराशेषशिष्यालि सन्त्राणशीलं बालार्कनीकाशचेलम् बोधिताशेषवेदान्तगूढार्थजालं श्रीशङ्कराचार्यवर्यम् सर्वलोकैकवन्द्यं भजे देशिकेन्द्रं श्रीशङ्कराचार्यवर्यम् रुद्राक्षमालाविभूषम् चन्द्रमौलीश्वराराधनावाप्ततोषं विद्राविताशेषदोषम् भद्रपूगप्रदं भक्तलोकस्य नित्यं श्रीशङ्कराचार्यवर्यम् सर्वलोकैकवन्द्यं भजे देशिकेन्द्रं श्रीशङ्कराचार्यवर्यम् पापाटवीचित्रभानुं ज्ञानदीपेन हार्दं तमोवारयन्तं द्वैपायन प्रीतिभाजम् सर्वतापापहामोघबोधप्रदन्तं श्रीशङ्कराचार्यवर्यम् सर्वलोकैकवन्द्यं भजे देशिकेन्द्रं श्रीशङ्कराचार्यवर्यम्।